क्षस्थल नित्यवास रसिकां तत्क्षान्ति संवर्धिनीं पद्मालंकृत पाणि पल्लव युगां पद्मासनस्थां श्रियं वात्सल्य ब्राह्मणे सुमृदवाहिताम् पावमाने द्विजन्तुनः यमलोकमथोऽहम् कामान् समर्थयन्तुनः देवैः समाभृताः पावमाने स्वस्तेनेः ब्राह्मणे सुमृदगम हितं येन देवा पवित्रेण आत्मानं पुनदेशदा तेन सहस्रधारेण पावमान्य पुनन्तु वा प्राजापत्यं भवितं सदोद्यामगम हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्मपुनीमहे इन्द्रसुनीति सहमावृणातु स्वामस्वस्यावरुणसमीक्ष्यामोराजाप्रणाभिपुनार्वाद्वादवेदामोदयन्यावृणाभूर्भुवस्वाक्षयोरावृणीमहे दारुण्यज्ञाय दारुण्यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वङ्गिजाभिर्जम् सन्नास्तद्विपदे सञ्जतुष्पदे ॐ शान्ति शान्ति शान्तिः। Yeah.
अस्मान स्वावेश भवान येमहे जुषस्वासादयदुष्पदयति चतुपदे वास्तुं सदा देहे सक्षेमहे रन्मया क्षेमे उत योगे वरुणायुयं पादा स्वस्ति भेदे स्वस्ति भे सदा नहायते आयं प्रातिरिति सायं प्रातः अग्निहोत्रमित्यग्निहोत्रं ज्योति आहुति शकाहुति वाताः उपेति धत्ते यजमानः अहोरात्राणि वै एतस्या इष्टकाः यः आहिताग्निरित्याहिता अग्निः यत् सायं प्रातरिति सायं प्रातः ज्योति अहोरात्राणि रात्राणि एव आप्वा इष्टकाः कृत्वा उपेति धत्ते यजसा समानत्वा ज्योति तदा अक्षरे तदसा अक्षराः विराजति विराटे विराज मिति वीराजमो एव आप्त्वा इष्टकान् कृत्वा उपेति धत्ते अथो इति विराजिति विराजि एव यज्ञम् आप्नोति जित्यश्चित्यः अस्य भवति तस्मात् यत्रादशा उषित्वा प्रजातीति प्रजाति तद् यज्ञवास्तुति यज्ञवास्तु अस्तु एव तत् यत् ततः अर्वाचीनम् रुद्रः खलु वै वास्तुष्पतिरिति वास्तोः पतिः आहुत्वा वास्तोष्पदीयमिति वास्तोः पदीयम् प्रयाजाति रुद्रायणम् भूत्वा अग्निः अनोत्थायेत्यनोत्थाय अन्यात् वास्तोष्पदीयमिति वास्तोः पदीयम् ज्योति भागधेयेन विभागधेयेन एवायनम् समयति न रक्षते यजमानः यत् युक्ते जुयाद् यथा प्रजादयति प्रायादे वास्तौ आहुतिमित्याहुतिः ज्योति दादृते युक्ते जुयाद् यथा क्षेमे आहुतिमित्याहुतिः ज्योति दादृगे वाचते आहुतम् अस्य वास्तुस्मदीयमिति वास्तोः प्रतीयः स्यात् दक्षिणः युक्तः भवति सौर्यः अयुक्तः अथ वास्त्वष्पदीयमिति वास्त्वः प्रदीयम् ज्योति उभयम् एव अकः अपरिवर्गमित्यपरिवर्गमेवायेनो समयति यदेकया जुहुया देर्व्योऽपमिति दर्वे होमम् कुर्याते प्रोणवाक्यामिति पुरः अनुवाक्या अनोच्छेत्यनोच्यायाज्यया ज्योतिषदेवत्वाय दिषदेवात्वायायते हुते आरभ्यादित्या आरभ्याते रुद्रम् ग्रहान् अन्वारोहयेदित्यनो आरोहयेते यद् अवक्षाणानि जवाक्षाणानि असंरक्षाप्येत्यसाम् वृक्षाप्यापयाय प्रायाजाते यथा यज्ञवेशसमिति यज्ञवेशसं वा आदहनमित्या दहनं वा तादृगे एव तदे अयं योनिः इति अरण्याः समारोहयति आरोहयति एषः वै अग्नेः योनिः स्वे एव येनम् योनोः समारोहयतीति सम् आरोहयति अथो इति खलु आहूयते अरण्योः समारोढयति सम् आरूढस्येः देवृति अस्याग्निः सीदे पुनराधेय पुनः आधेयः स्यात् इति याते अग्नेः यज्ञया तनोहोतया यदि तिरोह इति आत्मन् समारोहयत इति आरोहयते यजमानः अग्नेः योनिः स्वायामेव योन्याम् समारोहय इति सा
आरोहयते त्वम् अग्ने बृहद् वयः दधासि देवदासुषे कविः गृहपतिरिति गृहापतिः युवाट्यवाटिति हव्यावाट अग्ने अजरः पिता नः विभुरति विभो विभावेति विभावा सुदृशे कैरि सुदृशीकः अस्मे इति स्वार्हवत्याः समिदेशः स्मात्के समिः स्रवागुंसि त्वां चावसः विवादं नाम रामेः प्रियस्त त्वयि प्रिया स्वतः वनस्पतिः ब्रह्मा देवानां पदवीर्दिपदावेः कवीनां ऋषिः विप्राणां महिषा मृगाणां सेनः रुद्राणां स्वधिभिर्दि स्वादितिः वनानां स्वमः पवित्रम् अदिति भन्न एति विश्वदेवमिति विश्वादेवम् सद्पदिमिति सद्पदिम् सोक्तैरिति सोक्तैः अद्य वृणीमहे सत्यसवमिति सत्यसवम् सवितारम् एति सत्येन रजसा वर्तमानः निवेशयन्निति निवेशयन् अमृतम् मर्त्यञ्जयेन सविता रथेन एति देवः याति भुवना विपश्यन्निति विपश्यन् यथा नः अदितिः करदेवस्वेन्द्रेभ्य गिरिन्द्रेभ्यः यथा गवे यथा तोकाय प्रियम् मानः तोके धनये मानः आयुषि मानः गोषु मानः अश्वेषु रीर्षः वीरान् मानः रुद्राभौमितः वधेः हविष्मन्तः नमसा विधेमते उदप्रुत इत्युदा पुरः नामयः रक्षमाणाः वावदता भ्रियस्या युवा घोषाः गिरिभ्रज गिरिगिरिभ्रजः ऊर्मयः मदन्तः बृहस्पतिम् अभीति अर्काः अनावन्नकुंसैः इव सखिभिरिति सखिभिः वावदद्भिरिति वावदद्भिः अस्मन्मया नीत्यस्मन् मयानि नहनाव्यस्यन्निति वि अस्यन् बृहस्पतिः अभिकनिकदिभिकनिकृते काः उदारेति अस्तौ उदिति च विद्वान् अगायते इति इन्द्रासानसें रयें सजित्वानमिति सा जित्वानं सदा सहमिति सदा सहं वर्षिष्ठ पूतये फला प्रेति साहिले पुरोहोतेति पुरोहोता शत्रून् ज्येष्ठः देः दृढसाहायः अस्तु इन्द्रायेति फला दक्षिणेनावसूनि सिन्धूनाम् अशीरेवतीनां तां सुदस्यादिदये सद्यः वृद्धः अजागताः इन्द्रादेश्याया सुक्रतो विदिशो भुवः त्वाम् इन्द्र ब्रह्मणा महान् भुवः विश्वेषु भवनेषु यज्ञः भुवान् चौद्धः विश्वस्मिन् भरे ज्येष्ठः च मन्दः विश्वदर्शन इति विश्वदर्शने चर्षणि धृत इति चर्षणि धृतः शवः देवस्य सानसिं सत्यं क्षेत्रश्रवस्तमिति क्षेत्रश्रवः तमं मित्रः जनान् यातयति प्रजानन्निति प्राजानन् मित्रादाधार पृथिवीम् उदाद्यां मित्रः कृष्टिः अनिमिषेत्य निमिषाभीति चष्टे सत्याय हव्यां घृतवदिति घृतावते विधे मातृति सः मिषामन्तः अस्तु प्रयस्वानेयः आदित्यदिक्षति व्रतेन नान्यतेः न जीयते त्वतः नायनम् अनुहः अश्नोति अनिदा न दूरात् यते हि ते विसहायता प्रति देवा वरुणा व्रतं मिणीमसि जवि जवे दिद्यवे जवे यत् किम् यां वरुणादैव्ये जने अभिद्रोहमित्यभिद्रोहम् मनुष्याः चरामसि यद् तव धर्म आयुयो विमानः तस्मात् येन सह
सत्यम उतायते न विद्मा सर्वाता स्थिरा इव देव अथ ते श्यामा वरुणा प्रिया सह पूर्णावश्चाद उद पूर्णा पुरस्ताद उदिति मध्यतः पौर्णमासीति पौर्णमासी जिगाजातस्यां देवाः अधीति संवदन्त इति स वसन्तः उत्तम इत्युत्तमे नागेः इह मादयन्ताम् यत् ते देवाः अददुः भाकधेयमिति भाकधेयम् अमावास्य इत्यमावास्येः संवदन्त इति संवदन्तः महित्वेति महित्वासानः यज्ञम् बिभ्रे विश्ववार इति विश्व वारेरयेम् नहादेहि सुभग इति सुभगेः सुवीरमिति सुवीरम् निवेशनीति निवेशनि सङ्गमनिति सङ्गमनि वसूनाम् विश्वारूपाणि वसूनि आवेशयन्तीत्यावेशयन्ति सहस्रपोषमिति सहस्रपोषम् सुभग इति सुभग आरलानासारः इति गण्यवर्चसा संविधानेति सम् अग्नि सोमावित्यग्निः सोमौ प्रथमौ वीर्येण वसूने रुद्राणि आदित्याने यन्वदम् माध्यम् हि पौर्णमासमिति पौर्णमासौ दृढेताम् ब्रह्मणा वृद्धौ सुकृतेन सुकृतेन आदौ अथ अस्मभ्यमित्यस्माभ्यम् सहवीरामिति सह वीराहम् रयम् नीति यत्सदम् आदित्याः च अङ्गिरसः अग्नेन एते अदधता ते दृशपूर्णमासा विदृशा पूर्णमासौ सन्ने तेषामङ्गिरसा निरुक्तमिदिनिः उक्तम् अभि आसीत् अथ आदित्याः एतौ होमो अवसन्ने तौ अयुहो ततः वैते दृशपूर्णमासा विदृशा पूर्णमासौ पूर्वे एति अलभन्ता दृशपूर्णमासा विदृशा पूर्णमासौ आलभमानहित्याहमानः एतौ होमो पुरस्तादे हुयात् साक्षादिति साक्षात् एव दशपूर्णमासाविति दर्शा पूर्णमासौ येति लभतेः ब्रह्मवादिनगति ब्रह्मवादिनः वदन्ति सः तु वै दर्शपूर्णमासाविति दर्शा पूर्णमासौ येति लभेदायः येन योः अनुलोममित्यनो लोमां चापि लोममिति प्रति लोमां च विद्याते इति अमावास्या वास्यायाः ऊर्ध्वम् तत् अनुलोममित्यनो लोमम् पौर्णमास्या इति पौर्णमास्यै प्रतिचीनम् तद् प्रतिलोममिति प्रतिलोमम् यत् पौर्णमासीमिति पौर्णमासीम् पूर्वामालभेदेत्यालभेद प्रतिलोममिति प्रतिलोमम् एनौ येति लभेद अमुम् अवक्षीयमानमित्यपक्षीयमानम् अनु अपेति क्षीयेतारस्वतोः तेजुभुजाते अमावास्येत्यमावास्या वै सरस्वती लोममित्यनो लोमम् एव येनोः येति लभतेः अमाम् आप्यायमानमित्याप्यायमानम् अनु येति व्यायतेः आज्ञा वैष्णवमित्याज्ञा वैष्णव एकादशकबालमित्येकादश बालम् पुरस्तादे निरतिमभेदे सरस्वती चरम् सरस्वते द्वादशकपालमिति द्वादशकपालम् यत् आज्ञयः भवति अग्निः वै यज्ञमुखमिति यज्ञामुखम् यज्ञमुखमिति यज्ञामुखम् एव ऋद्धिम् पुरस्तादे सत्ये यद् वैष्णवः भवति यज्ञः वै विष्णोः यज्ञम् एव आरभ्येत्यारभ्यादिति धनुते सरस्वत्यै चरोः
भवति सरस्वते द्वादश कपालमिति द्वादश कपालम् अमावास्येत्यमावास्याः वै सरस्वती पूर्णमास इति पूर्णमासः सरस्वादौ एव साक्षादिति साक्षात् इति रभते रुध्नोति आभ्याम् द्वादश कपाल इति द्वादश कपालः सरस्वते भवति मिथुनत्वायेति मिथुनात्वाय प्रजाद्य इति प्राजा मिथुनौ गावो दक्षिणा वै इन्द्रम् दक्षिणा समृद्ध्या इति समृद्धये ऋषयः वै इन्द्रम् प्रत्यक्षमिति प्रति अक्षम् न अपश्यन् वसिष्ठः प्रत्यक्षमिति प्रति अक्षम् अपश्यते सः अब्रवीत् ब्राह्मणम् तेः वक्ष्यामि यथा त्वत्पुरोहिता इति त्वत् पुरोहिताः प्रजा इति प्राजाः प्रजनिष्यन्ते इति प्राजनिष्यन्ते अथ माः इतरेभ्यः मा प्रेति इति तस्मै एतान् स्वमभागान् इति स्वमभागान् अब्रवीतः वसिष्ठपुरोहिताः वसिष्ठपुरोहिताः प्रजा इति प्राजाः प्रेति अजायन्त तस्मात् वासिष्ठः ब्रह्मा कार्यः प्रेति एव जायते रश्मिः असिक्षया या त्वाक्षयो जिन्वा इति
इति आह मनुष्या आह वै धर्म मनुष्येभ्य यज्ञ प्रेति आह अन्वितिरिचनो इति असि दिवे त्वाः दिवं जिन्वा इति आह देवा लोकेभ्य यज्ञ प्रेति आह विष्टम्भैति वि स्तम्भः असि वृष्टिः त्वाः वृष्टिं जिन्वा इति आह वृष्टिं एव अवेदि रुन्धेः प्रवेदि प्रावा असि अनुवेत्यनो वा असि इति आह न त्वायेति मिथुना त्वाया वशिके असि वसुभ्यगिति वसुभ्यः त्वाः वसूने जिन्वा इति आह अष्टौ वसवः एकादश रुद्राः द्वादश आदित्याः एतावन्तः वै देवाः देभ्यः एव यज्ञ प्रेति आह रोजः असि पितृभ्य इति पितृभ्यः त्वा पितॄन् जिन्वा इति आह देवान् एव पितॄन् अनुसमिति तनोति तन्तुः असि प्रजाभ्यगिति प्राजाभ्यः त्वाः प्रजा इति प्राजाः जिन्वा इति आह पितॄन् एव प्रजा इति प्राजाः अनुसमिति तनोति वृतनाशाट् असि पशुभ्य इति पशुभ्यः त्वाः पशून् जिन्वा इति आह प्रजा इति प्राजाः एव पशून् अनुसमिति तनोति रेवते असि ओषधीभ्य इत्योषधीभ्यः त्वाः ओषधीः जिन्वा इति आह ओषधीषु एव पशून् वृदिति स्थापयति अभिजित्यभिजते असि युक्त ग्रावेति युक्त ग्रावा इन्द्राय त्वाः इन्द्रो जिन्वा इति आह विजित्या इत्यभिजित्यैः अधिपतिरित्यधिपतिः असि प्राणायेति प्राणाय त्वाः प्राणमिति प्राणान् जिन्वा इति आह प्रजास्विति प्राजासो एव प्राणानिति प्राणान् दधाति त्रिवृदिति त्रिवृते असि प्रवृदिति प्रावृते असि इति आह मिथुनत्वायेति मिथुनात्वाय सकोरोह इति संरोहः असि निरोहैरिनिरोह असि इति आह प्रजात्यायिति प्राजात्यै वसुकः असि वेदस्य वेदसिः असि वस्यतिः असि इति आह प्रतिष्ठित्या इति प्रतिष्ठितैः अग्निना देवेन वृतनाः जयामि गायत्रेण छन्दसा त्रिवृतेति त्रिवृता स्तोमेन सन्तरेणेति रथं तरेण साम्ना वषट्कारेणेति ेण वज्रेण पूर्वजान् पूर्वजान् भ्रातृजान् अधरान् पादयामि अवेति येनान् बाधेः प्रीति येनानेन देः अस्मिन् क्षये अस्मिन् भूमिलोक इति भूमिलोके यः अस्मान् द्वेष्टियं च वयं विष्णः विष्णो क्रमेण अधीति येनान् ग्रामामि इन्द्रेण देवेन वृतनाः जयामि त्रेष्टुभेन पञ्चदशेनेति पञ्चदशेन सोमेन बृहता साम्नाकारेणेति वषडे कारेण वज्रेण सहजानि सहजानेभे देवेभे वृतनाः जयामि जागरेण छन्दसा सप्तदशेनेति सप्तदशेन सोमेन वामदेव्येति वाम देव्येन साम्नाकारेणेति वषडे कारेण वज्रेण अपराजानित्यपराजान् इन्द्रेण सयुजैति सायुजः वयं सा सख्यमारण्यतः घ्नन्तः वृत्तानि अप्रदीयते अग्नेः तेजः तेन अहं तेजस्वी भूयासं यद् देहे अग्नेः वच्यः तेन अहं वच्यस्वी भूयासं यद् देहे अग्नेः हरः तेन अहं हरस्वी भूयासं ये देवाः यज्ञः न इति यज्ञः यज्ञमुष इति यज्ञामुषः अन्तरिक्षेयाम् अधीति आसते अग्निः महातेभ्यः रक्षतो गच्छेम सुकृत गति सुकृतः वयम् एति अगन्मा मित्रा वरुणेति मित्रा वरुणाः वरेण्याः रात्रीणां भागः शिवयोः यः अस्ति नागमः गृह्णानाः सुकृतस्येति सुकृतस्य लोके तृतीये पृष्ठे अधीति रोचने दिवाये देवाः
यज्ञमुषः अन्तरिक्षे अधीति आसते वायुः महादेभ्यः रक्षतो गच्छेम सुकृतैति सुकृतः मयाः ते रात्रिः सवितः देवयानेरिति देवायानेः अन्तराद्या वा पृथिवी इति पृथिवी बृहन्ति दिवीयन्ति गृहैः च सर्वैः प्रजयति प्राजया नो अग्रे स्वाहारोहणाः तरतारजांसि देवाः यज्ञाहनः यज्ञमुष इति यज्ञमुषः दिवि अधीति आसते सूर्यः आतेभ्यः रक्षतो गच्छेम सुकृत इति सुकृतः वयं येन इन्द्राय समभर इति साम् अभरः वयांसि उत्तमेने चतुर्थमेन हविषा जातवेद इति जाता वेदः तेन अग्नेः त्वाम् उदावर्धया इमां सजातानामिति सजातानां श्रेष्ठ्ये येति देहि येनम् यज्ञः न इति यज्ञः वै देवाः यज्ञमुष इति यज्ञमुषः सन्ति ते येषु लोकेषु आसते आददाना इत्याह आददानाः विमत्स्नाना इति विमत्स्नाना यः ददाति यः यजते तस्य देवाः यज्ञः न इति यज्ञाहनः पृथिव्याम् अधीति आसते ये अन्तरिक्षे ये दिवीति आहान एव लोकान् दीत्वा सगृह इति सा गृहः समसृति सा वसुः सुवर्गमिकं लोकं ये अपेति वै सोमेन ये जानाः देवताः च यज्ञः च क्रामन्ति आग्नेयं पञ्चकपालमिति पञ्च कपालमुहूदवसानीयमित्युत अवसानीयम् निरदेववेदे अग्निः सर्वाः देवताः पाङ्गा यज्ञः देवताः च एव यज्ञं च अवेति रुन्धे गायत्रः वै अग्निः गायत्रछन्दा कृति गायत्रा छन्दाः तां छन्दसा वेति अर्थयति यदे पञ्चकपालमिति पञ्चकपालः करोति अष्टाकपाल इत्यष्ट पञ्चकपालमिति पञ्चकपालः करोति अष्टाकपाल इत्यष्टाकपालः कार्यः अष्टाक्षरे त्यष्टा अक्षराः गायत्री गायत्रः अग्निः गायत्र छन्दा इति गायत्र छन्दाः स्वेन एव एनम् छन्दसा समिति अर्थयति पङ्क्तौ याज्ञानुवाक्ये याज्ञा अनुवाक्ये भवतः पाङ्क्तः यज्ञः तेन एव यज्ञातेन एति सूर्यः महादेवः देवेभ्यः पादो वायुः अन्तरिक्षात् यजमानः अग्निः महापादो चक्षुषः रक्षः सूषा सविताः विश्वदर्शन इति विश्वदर्शनेः एतेभिः सोमानामभिर्दिनामाभिः विधेमतेः सोमानामभिर्दिनामाभिः विधेमतेः अहं परस्तादे अहम् अवस्तादे अहं ज्योतिषादिति तमः वारायते अन्तरिक्षं तदे अभूत् अहं सूर्यं उभयदर्शाहं भूयासं उत्तमयजुरुतमः समानाः समुद्रादेति अन्तरिक्षात् प्रजापतिरिति प्रजापतिः दधिमित्युदधिं जावयाति इन्द्रावेति स्वसुमरुदः वैजयन्तो पृथिवीं भिन्धि इदं दिव्यां नभा उत्तः दिव्यस्य नः नहामि यत् आदित्यः एकः ऋतः यत् अग्निः स्वोदधीः प्राचेति प्राश्यौ आदित्यं ज्योतिरुपसून् अन्तः दधाति अथो इति वोषधीषु एव वसून् व्रतीति गति कविः यज्ञस्य वीति धनोति मन्थागस्य पृष्ठे अदिति रोचने दिवहायेन हव्यं वहसि यासि दूतः इदः प्रचेता इति प्राचेताः मुदः सनीयानेयाः ते विश्वाः समे इति संमितः सन्ति अग्नेयाः पृथिव्याः सूर्येयाः ताः ते गच्छन्तु आहुतमित्य
Hey!
नारायणाय विद्महे वासुदेवाय धीमहि చెలువపురాశి కన్నె నీ రాశి కూటమి కలిగిన రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపురాశి కన్నె నీ రాశి కూటమి కలిగిన రాశి కొను కుంభరాశి చెలగు హరిమధ్య కొను సింహరాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి కలిగిన రాశి సతికి కన్నె రాశి చిన్ని మకరాంతపు పై ఎద చేడకు మకర రాశి కన్నె పాయపు సతికి కన్నె రాశి వన్నెమై పైడి తుల దూగు వనితకు తులా రాశి పిన్నని వాడి గోళ్ళ సతికి వృశ్చక రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి